नमस्कार मित्राणि शुभसन्ध्या। OSSTT विंशति एकविंशतिवर्षस्य ये विद्यार्थिनः सन्ति तेषां कृते अद्य वयं भाषासाहित्यशिक्षणपद्धतीनां सन्दर्भे एकं स्वतन्त्रं सत्रम् आनीतवन्तः। अद्य वयम् अस्मिन् चर्चासत्रे चर्चां कुर्मः गद्यप्रशिक्षणं कथं कुर्मः पुनश्च गद्यपाठयोजना सम्पर्के। तर्हि प्रारम्भं कुर्मः एव। जानीमः कथं भाषासाहित्यशिक्षणं भवति। यदि एकवारं वयं सिलबस् पश्यामः तत्र किमस्ति भाषासाहित्यशिक्षणप्रशिक्षणपद्धतिमध्ये गद्यपाठनं कथं करणीयं पुनश्च पद्यपाठनम् अस्माकं कथं करणीयं, तत्र अस्माकं पाठ्ययोजना कथं भवेत्, तद् अस्माकं लक्ष्यं कानि कानि साधनानि अस्माकं सविधे भवेत् इत्यादि सर्वेषु विषयेषु एव एतस्मात् सन्दर्भात् प्रश्नाः आगच्छन्ति। अतः एतस्मिन् विषये वयम् अद्य विस्तृतरूपेण चर्चां कुर्मः। पुनश्च ये केऽपि परीक्षोपयोगिनः प्रश्नाः सन्ति तेषां सन्दर्भे अपि चर्चामपि कुर्मः एव। गद्यं साहित्यम् इत्युक्ते किं, प्रारम्भिकसमये सामान्यं विषयान् जानीमः, अनन्तरमेव गद्यसाहित्यप्रशिक्षणं कथं कुर्मः, अस्माकम् उद्देश्यं किम् अस्ति, एतेषु विषयेषु चर्चां कुर्मः एव। यदि पश्यामः चेत् संस्कृतसाहित्यं द्विधा भवति। एकं भवति गद्यम्, अन्यम् एकम् अस्ति पद्यम्। अर्थात् गद्यरूपेण संस्कृतसाहित्यं दृश्यते, केषुचित् स्थानेषु पद्यरूपेण दृश्यते एव। तत्र गद्यसाहित्यमपि द्विविधं भवति। एकं भवति दृश्यगद्यम्, अन्यमेकं भवति श्रव्यम् इति। दृश्यश्रव्यरूपेण गद्यमपि विभाजनं द्वयं भवति। गद्यम् इत्युक्ते किं, बहुवारं प्रश्नमपि आगच्छति। ब्रूतबन्धरहितं गद्यम्, अर्थात् ब्रूत इत्युक्ते छन्दं, छन्दबन्धरहितम् अर्थात् छन्देन यद् वाक्यं नास्ति तदेव गद्यम् इति वयं वक्तुं शक्नुमः एव। अर्थात् बहुवारमपि प्रश्नं पृच्छति, ब्रूतबन्धरहितं किम्, अथवा डेस् रहितं वाक्यं गद्यं भवति, ब्रूतबन्धरहितं वाक्यं गद्यम् इति प्रसिद्धम् अस्ति एव। गद्यम् इति पदं कथं निष्पन्नं भवति इत्युक्ते गद् धातुः यत् प्रत्यययोगेन गद्यपदः निष्पन्नः भवति। सरलं व्यावहारिकं वाक्यं यत् अस्ति तदेव गद्यम् अस्ति। अत्र यानि यानि वाक्यानि लिखितानि सन्ति तानि वाक्यानि अपि गद्ययुक्तानि सन्ति। अहं यद् वदामि तदपि गद्ययुक्तं भवति। गद्यपद्यमध्ये तथा प्रभेदः नास्ति। पद्यं किञ्चित् कष्टकरं भवति, यतोहि तत्र कर्ता कर्म क्रिया इत्यादीनां समावेशः एकत्र न दृश्यते, पङ्क्तौ एव ते न भवन्ति। अतः पद्यं किञ्चित् कष्टकरं भवति, किन्तु गद्यं किम् अस्ति, अत्यन्तं सरलं भवति, यतोहि अत्र सरलं व्यावहारिकवाक्यानि यत्र भवन्ति तदेव गद्यम् इति वयं वदामः। अत्र कर्ता कर्म क्रिया एते सर्वे एव क्रमानुसारेण एव भवन्ति। अतः वदामः वयं सरलं व्यावहारिकं वाक्यं गद्यम् इति। गद्यकवीनां निकषं वदन्ति कश्चन अत्यन्तं महत्त्वपूर्णवाक्यमस्ति, एतदपि स्मरणे स्थापयन्तु, परीक्षासु अपि प्रश्नमपि पृच्छति। परवर्ती प्रश्नः अस्ति, प्रारम्भिकसमये गद्यं कुत्र वयं दृष्टवन्तः, यदस्माकं आदिवाङ्मयः भवति वेदः, प्रथमं तु ऋग्वेदः भवति, अनन्तरं यदि यजुर्वेदं वयं पश्यामः, यजुर्वेदे एव गद्यं वयं द्रष्टुं पारयामः। लिखितमपि अस्ति गद्यात्मकयजुर्वेदः इति। गद्यसाहित्यं कुत्र द्रष्टुं पारयामः, हर्षचरितं भवतु, दशकुमारचरितं भवतु, एतेषु स्थानेषु वयं गद्यसाहित्यं द्रष्टुं पारयामः एव। गद्यसाहित्यस्य इदानीं सामान्यरूपेण प्रकारभेदं कुर्मः। यथा अस्माकं भाषा अस्ति, वैदिकवाङ्मयः अस्ति, अनन्तरं लौकिकवाङ्मयः आगच्छति, पुनः इदानीमपि संसारः अस्ति। तथैव संस्कृतस्य गद्यपरम्परा अपि तथैव अत्यन्तविशाला वर्तते एव। वैदिकसाहित्यम् एकवारं पश्यामः चेत् वैदिकसाहित्ये किम् आसीत्, आरण्यकम् आसीत्, उपनिषदः आसीत्, वैदिकसाहित्ये एव। परवर्ती समये वैदिकसाहित्यात् परं किम् आगच्छति, पौराणिकसाहित्यं, पौराणिकगद्यसाहित्यं। पौराणिकगद्यसाहित्ये किं भवति, लौकिकगद्ययोः समावेशम् अत्र दृश्यते। यथा पुराणानि वक्तुं शक्नुमः। पौराणिकगद्यसाहित्यम् इत्युक्ते पुराणानि, रामायणं, महाभारतम्, एते ग्रन्थाः पौराणिकगद्यसाहित्ये एव सम्मिलिताः सन्ति। अर्थात् बौद्धिकलौकिकग्रन्थयोः समावेशं। प्रारम्भिकलौकिकग्रन्थमपि वदन्ति रामायणम्। अतः वैदिकलौकिकयोः समावेशं, गद्ययोः समावेशः यत्र दृश्यते तदेव भवति पौराणिकगद्यसाहित्यं। तृतीय अस्ति शास्त्रीयसाहित्यम्, अर्थात् लौकिकसाहित्यमिति सम्पूर्णरूपेण वक्तुं शक्नुमः। यत् किमपि अस्माकं चन्द्रगुप्तस्य समयं भवतु, भर्तृहरेः समयस्य भवतु, एतत् सर्वं भवति किम्, अस्माकं शास्त्रीयसाहित्यं। शास्त्रीयसाहित्ये के समागच्छन्ति इत्युक्ते अर्थशास्त्रं भवतु, कादम्बरी भवतु, एते सर्वे अस्माकं शास्त्रीयगद्यसाहित्यस्य अन्तर्भुक्ताः वर्तन्ते एव।
एतदेव आसीत् गद्यस्य प्रकारभेदः। कदाचित् प्रश्नः भवितुमर्हति एव। निम्नोक्तेषु कः गद्यस्य वैदिकगद्यसाहित्यस्य अंशः अस्ति? परवर्ती प्रश्नं पश्यामः। संस्कृतगद्यस्य विशेषताम् एकवारं पश्यामः। विशेषतां यदा पश्यामः, संस्कृतगद्यसाहित्यम् अत्यन्तं आनन्ददायकं भवति, अत्यन्तं सुमधुरं भवति। उदाहरणरूपेण अत्र एकं द्वयं बिन्दुम् अहमपि स्थापितवान्। समासबहुला शैली अत्र अस्ति। अत्र यदि संस्कृतगद्यसाहित्यं वयं पश्यामः, अत्र समासस्य बहुलः प्रयोगः दृश्यते एव। यथा उदाहरणरूपेण अत्र वाक्यं भवति, राजा सिंहासने उपविशति। अत्र सिंहासने इति कः एक नूतनः बालकः शृणोति चेत् सः किञ्चित् कन्फ्यूस् भवति एव। सः चिन्तयति सिंहासनम् इत्युक्ते किं? सिंहासनम् अत्र समासः अस्ति। सिंहचित्रितम् आसनं सिंहासनं। कदाचित् तस्य छात्रस्य मनसि अपि आगच्छति, सिंहः यत्र वदति वसति तस्मिन् आसने वसति वा। अतः समासस्य अत्रापि बहुलः प्रयोगः दृश्यते एव। अधिकाधिकं वयं द्रष्टुं पारयामः संस्कृतसाहित्यक्षेत्रे समासस्य प्रयोगं। पुनः भाषातत्त्वानां ज्ञानम्। अत्र भाषायाः अपि सुसमृद्धरूपेण प्रयोगः वयं द्रष्टुं पारयामः। भाषायाः अपि अत्र बहु महत्त्वम् अस्ति। यथा उदाहरणरूपेण रामायणम् इति शब्दं भवन्तः स्वीकुर्वन्तु। तत्र रामायणशब्दस्य महत्त्वं किञ्चित् भवन्तः ज्ञातुं पारयन्ति। किं भाषातत्त्वम् अत्र किमस्ति? रामस्य अयनम्, अर्थात् रामः येन मार्गेण गत्वा सफलतां प्राप्तवान् तदेव मार्गम् अस्माकम् आचरणीयम्। एवं प्रकारेण विशालविषयम् एव एकस्मिन् शब्दे एव अत्र संस्थापयति। अतः भाषातत्त्वानाम् इतः वयं ज्ञानं प्राप्तुमपि शक्नुमः एव। परवर्ती बिन्दुः अस्ति गद्यपद्योः सम्मिश्रणं। यद् भवन्तः यत्किमपि संस्कृतगद्यसाहित्यं पश्यन्ति तत्र पद्यस्य महत्त्वम् अस्ति एव। यथा प्रारम्भिकसमये वैदिकमङ्गलाचरणं भवतु, मध्ये मध्ये एकं श्लोकं भवतु। अतः संस्कृतगद्यसाहित्ये गद्यपद्योः सम्मिश्रणं सर्वत्र दृश्यते एव। तथा अन्य भाषासु न दृश्यते। यथा संस्कृतक्षेत्रे दृश्यते, संस्कृतगद्यसाहित्ये दृश्यते, तथा अन्यसाहित्यक्षेत्रेषु न दृश्यते एव। अत्र गद्यपद्ययोः उभयोः एव सम्मिश्रणम् अत्र बहु सम्यक् रूपेण एव द्रष्टुं वयं पारयामः। मध्ये मध्ये एकं श्लोकं भवतु, एकं सुभाषितं भवतु, एतत् सर्वं तत्र उपलब्धः भवति एव। परवर्ती बिन्दुः अस्ति विचारविनिमयो सिद्धान्तयोः वर्णनस्य उचितमाध्यमं भवति। संस्कृतगद्यसाहित्यं यदि पश्यामः तत्र एवं प्रकारेण बहवः बिन्दवः सन्ति। यथा विचारविनिमयसिद्धान्तः, अर्थात् स्वस्य चिन्तनम् अभिव्यक्तिं परिप्रकाशनार्थमपि बहव्यः कवयः, बहव्यः प्राबन्धिकाः, लेखकाः एतेषां विषये एव बहु किमपि लिखितवन्तः, रचितवन्तः। विचारविनिमयसिद्धान्तः अर्थात् यथा विष्णुशर्मा राजकुमाराणां मतिपरिवर्तनाय, तेषां कृते ज्ञानप्रदानाय पञ्चतन्त्रस्य रचनां करोति। अर्थात् पशुपक्षीणां चरित्रम् आधारीकृत्य यथा राजकुमाराणां मतिपरिवर्तनं ते कुर्वन्ति, तेषां कृते सम्यक् ज्ञानप्रदानं कुर्वन्ति, तथैव विचारविनिमयनिमित्तमपि गद्यसाहित्यस्य महत्त्वम् अधिकाधिकं वर्तते एव। यदि पश्यामः तर्हि मुख्यम् उद्देश्यं किम् अस्ति? भाषाज्ञान अभिवृद्धिकरणमेव एतस्य मुख्यलक्ष्यं भवति। गद्यं यदि वयं पठामः तर्हि कः लाभः भवति? अर्थात् भाषाज्ञानबुद्धिः भवति। एतदेव अस्माकं मुख्यम् उद्देश्यं भवति एव। यथा लघुबालानां कृते यत्र कुत्रापि भवतु, यदि गद्ये तथा पद्यस्य समावेशः समानरूपेण एव द्रष्टुं वयं पारयामः। तद् प्रारम्भिकसमये पश्यन्तु, प्राथमिकस्तरे छात्राणां कृते लघुकथा वर्तन्ते, पुनश्च यत्किमपि अस्माकं लघु लघु शिशुगीतानि अपि भवन्ति। अतः कथनस्य अभिप्रायः समानरूपेण एव वयं छात्राणां कृते सर्वेषां कृते एव गद्यपद्योः समावेशः वयं पश्यामः। किन्तु तत्र अधिकाधिकं कस्य प्रभावः भवति इत्युक्ते गद्यस्य। यतोहि भाषाज्ञान अभिवृद्धि वर्धनाय एतत् मुख्यं सहायकं भवति। अन्यमेकं लक्ष्यं किमस्ति? ग्रहणम् अभिव्यक्तिः च। गद्यद्वारा एव छात्राः विषयं ग्रहणं कुर्वन्ति, पुनश्च अभिव्यक्तिं कुर्वन्ति। अतः एतदपि अस्माकं कश्चन अत्यन्तं मुख्यलक्ष्यं भवति एव। यदा कदापि वयं छात्राणां गद्यसाहित्यं पाठयामः तदा अस्माकं लक्ष्यमपि भिन्नं भिन्नं भवति। यथा प्राथमिकस्तरे यद् लक्ष्यम् अस्ति तदेव स्नातकोत्तरे अस्माकं लक्ष्यं न भवति। यदि स्नातकोत्तरे यद् लक्ष्यं भवति तदेव लक्ष्यम् अस्माकं माध्यमिकस्तरे न भवति। अतः लक्ष्यम् उद्देश्यं सर्वेषु क्षेत्रेषु भिन्नं भिन्नं भवति। अतः प्रारम्भिकसमये प्राथमिकस्तरे अस्माकं संस्कृतगद्यपाठनस्य किं लक्ष्यमस्ति तदेकवारं पश्यामः। शब्दपद
पदबन्धानां प्रवाहेण पठनं तेषां शुद्ध उच्चारणम् अर्थात् प्रथमं लक्ष्यमस्ति अर्थात् पठनकौशलं भवतु अथवा भाषणकौशलस्य विकासम् अस्माकं छात्राणां यथा कथमपि भविष्यति तदर्थं शुद्ध उच्चारणस्य यथा तेषां ज्ञानं भवेत् तदर्थमपि अस्माकम् एकं लक्ष्यमस्ति अर्थात् प्राथमिकस्तरे प्रथमं लक्ष्यमस्ति ते कथं शुद्ध उच्चारणं करिष्यन्ति। परवर्ती प्रश्न विषय अस्ति विरामचिह्नानाम् अनुसारेण पठनस्य योग्यता उत्पादनं सम्यक् रूपेण विरामचिह्नानां प्रयोगं कृत्वा यथा कथञ्चित् ते वाक्यानां प्रयोगं करिष्यन्ति तदर्थमपि अस्माकं प्रयासः सर्वदा प्रचलति एव। विरामचिह्ने इत्युक्ते कुत्रचित् सम्पूर्णविरामचिह्नः भवति कुत्रचित् अर्धविरामः भवति अतः विरामचिह्नानां प्रयोगं कृत्वा सम्यक् रूपेण यदा ते वाक्यानां प्रयोगं कुर्वन्ति तस्मिन् काले किं भवति भावम् अपि सम्यक् रूपेण सर्वे प्राप्तुम् अर्हन्ति भावमपि ते सम्यक् रूपेण ग्रहीतुं समर्थाः भवन्ति। अतः शुद्ध उच्चारणं परवर्ती विषयः भवति विरामचिह्नानां समुचितप्रयोगः। परवर्ती बिन्दुं पश्यामः छात्राणां शब्दकोशे बुद्धीकरणं प्राथमिकस्तरे इतोपि एकं लक्ष्यमस्ति यथा छात्राणां शब्दकोशस्य बुद्धिः भविष्यति यावत् शब्दाः ते स्वस्य स्मृतिपटले स्थापयिष्यन्ति तावत् तेषां कृते किं भवति परवर्तीकाले अधिकाधिकसहायकं भवति एव। यावत् ते स्वस्य शब्दकोशस्य वर्धनं कुर्वन्ति तथैव माध्यमिकस्तरे पुनश्च स्नातकस्तरे तेषाम् ज्ञानवृद्धिः भविष्यति एव। परवर्ती विषय अस्ति नूतन शब्दानाम् अर्थ अवगम्य तेषां समुचित प्रयोगकरणम् अर्थात् नूतन शब्दानां वाक्यव्यवहारकाले ये के नाम गद्यपठनकाले ये केऽपि नूतन शब्दाः समागच्छन्ति तेषां प्रयोगः अर्थात् अधिकाधिक अव्ययपदानां प्रयोगं भवतु क्रियापदानां प्रयोगं भवतु तेषां वाक्ये प्रयोगं कृत्वा तेषाम् अर्थमपि ज्ञानं तेषां यथा कथञ्चित् भविष्यति तदपि अस्माकम् एकं तत्र लक्ष्यं भवति एव। प्राथमिकस्तरे इदानीं पर्यन्तं किं किं लक्ष्यम् अभवत् शुद्ध उच्चारणं विरामचिह्नानां समुचितप्रयोगः शब्दकोशस्य वृद्धिः पुनश्च नूतनशब्दानां वाक्ये प्रयोगः तेषां स्वजीवने व्यवहारं पुनश्च संस्कृतसाहित्यं प्रति रुचि उत्पादनं। यदि संस्कृतसाहित्यक्षेत्रे तेषां रुचिः न भवति तर्हि किमपि वयं तेषां वृद्धिं कर्तुं न शक्नुमः। अतः माध्यमिकस्तरं निर्भरं करोति प्राथमिकस्तरम् उपरि अतः माध्यमिकस्तरं प्रति स कथं गमिष्यति संस्कृतसाहित्यं प्रति यथा कथञ्चित् रुचिः आगमिष्यति। अतः वयं पश्यामः प्राथमिकस्तरे पञ्चतन्त्रकथाः भवन्ति हितोपदेशतः केचन कथाः भवन्ति पुनश्च सुभाषितानि भवन्ति यत्किमपि बालानां कृते अत्यन्तम् आवश्यकम् अस्ति यत्र कुत्रापि तेषां रुचिः समागमिष्यति तादृशाः कथाः एव तत्र वर्तन्ते एव। अतः प्राथमिकस्तरे शुद्ध उच्चारणं विरामचिह्नानां प्रयोगः पुनश्च शब्दकोशस्य वृद्धिः नूतनशब्दानां प्रयोगः पुनश्च संस्कृतसाहित्यक्षेत्रे रुचिः एतत् सर्वमपि प्राथमिकस्तरस्य केचन मुख्यबिन्दवः भवन्ति एव लक्ष्यं भवन्ति। इदानीं माध्यमिकस्तरं यदि पश्यामः माध्यमिकस्तरे किम् अस्ति नवमीतः द्वादशपर्यन्तम् एव अस्माकं माध्यमिकस्तरं भवति केषुचित् स्थानेषु नवमी दशमी एव माध्यमिकस्तरः भवति एव। अत्र किं लक्ष्यमस्ति शब्दानां शुद्ध उच्चारणस्य क्षमता उत्पादनम् अर्थात् इदानीं पश्यन्तु एवं प्राथमिकस्तरे किं भवति सन्धियुक्तशब्दानां सम्यक् रूपेण उच्चारणाय वयं प्रयासं कर्तुं न पारयामः अतः सन्धिविच्छेदं कृत्वा तेषां प्रयोगं वयं कुर्मः किन्तु माध्यमिकस्तरे तत् किञ्चित् सामान्यं भिन्नं भवति। माध्यमिकस्तरे किं भवति शब्दानां शुद्ध उच्चारणस्य क्षमता उत्पादनं ते कथञ्चित् अपि प्रत्येकस्य शब्दस्य सम्यक् रूपेण शुद्ध उच्चारणं करिष्यन्ति तदर्थम् अस्माकं लक्ष्यमेकं भवति। शब्दसुक्तिकोशस्य विकासः ये छात्राः सन्ति तेषां शब्दकोशस्य शब्दसूची यथा केचन जनाः सन्ति कश्चन मम मित्रमपि अस्ति सः किं करोति एकं दैनन्दिनी स्थापयति तत्र यत्किमपि नूतनं शब्दं सः प्रत्ययं प्राप्नोति तत्सर्वं सः तत्र संस्थापयति तस्य प्रयोगमपि स्वजीवने अनन्तरं करोति अनेन स्वस्य शब्दसूची इत्यस्य अपि विकासः भवति। अतः तेषां कृते वयं वदामः एकं शब्दसूचीं करोतु तत्र नूतनशब्दान् अपि योजयतु इति। परवर्ती समय बिन्दुः अस्ति लेखकानां विविध गद्यशैलीभिः परिचयप्रदानं। ये लेखकाः सन्ति अर्थात् संस्कृतसाहित्यस्य ये लेखकाः सन्ति तेषां लेखनशैलीविषये अपि ज्ञानप्रदानम्। अत्र प्राथमिकस्तरे तेषां गद्यतः किञ्चित् परिवर्त्य वयं स्थापयितुं शक्नुमः किन्तु माध्यमिकस्तरे तथा कर्तुं न शक्नुमः तां कथां साक्षात् अत्र संस्थापयामः वयं। पुनश्च
लेखकानां विविधगद्यशैलीभिः परिचितं करणीयम्। अर्थात् सः कथं समासस्य प्रयोगं करोति, अर्थात् सामान्यरूपेण वदामः व्याकरणगतज्ञानम् इति। सः कथं सन्धीनां प्रयोगं करोति, समासस्य कथं प्रयोगं करोति इत्यादि विषये अपि ज्ञानस्य प्रदानमेव। परवर्ती विषय अस्ति छात्रेषु कल्पनाशक्तेः सर्जनात्मकशक्तेश्च विकासः। ये छात्राः सन्ति तेषां कल्पनाशक्तेः विकासः कथञ्चित् भविष्यति तदर्थमपि प्रयासः करणीयः। पुनश्च सर्जनात्मकशक्तेः, कल्पना अर्थात् चिन्तनशक्तेः, ते यत्किमपि चिन्तयन्ति तत् कथं ते गद्यं पठित्वा स्वमातृभाषया प्रकाशयिष्यन्ति तदर्थं प्रयासः करणीयः। सर्जनात्मकशक्ति अर्थात् लेखनकौशलस्य विकासं कथं तेषां भविष्यति तदपि अस्माकम् एकं लक्ष्यं भवेत् एव। छात्रेभ्यः भाषायाः व्यावहारिकज्ञानं प्रदानं। ये छात्राः सन्ति ते तां भाषाम् अर्थात् संस्कृतं पठन्ति चेत् संस्कृतभाषां ते कथं स्वस्य जीवने व्यवहरिष्यन्ति तदपि अस्माकं कश्चित् लक्ष्यं भवेत् एव। परवर्ती अन्तिमं बिन्दुः भवति तुलनात्मक आलोचनात्मकदृष्ट्या विकासः। छात्राः यथा कथञ्चित् अपि तुलनां कुर्वन्ति, अर्थात् संस्कृते एकः कविः अस्ति, अन्य एकः उत्कलीयकविः अस्ति, एतयोः मध्ये तुलनां कथं करिष्यन्ति। केवलं संस्कृतकविः मध्ये तुलनामपि भवतु, भासस्य रचना कीदृशी अस्ति, कालिदासस्य रचना कीदृशी अस्ति, उभयोः मध्ये कः प्रभेदः, एतयोः मध्ये अपि यथा कथञ्चित् अपि ते सामान्यरूपेण वक्तुं समर्थाः भवन्ति। तदपि अस्माकं तत्र माध्यमिकस्तरे लक्ष्यं भवति। अर्थात् माध्यमिकस्तरे के उद्देश्यानि सन्ति, कानि उद्देश्यानि सन्ति इत्युक्ते शब्दानां शुद्ध उच्चारणस्य क्षमता उत्पादनं, शब्दसूचिवर्धनीया विकासनीयाः, पुनश्च लेखकानां लेखाभिः सह परिचयप्रदानं, पुनश्च छात्रेषु कल्पनाशक्तेः सर्जनात्मकशक्तेः विकासः, अग्रे अस्ति छात्रेभ्यः भाषायाः व्यावहारिकज्ञानप्रदानम्, अन्ते अस्ति आलोचनात्मक तुलनात्मकदृष्ट्या अपि विकासः। इदानीम् उच्चस्तरम् अर्थात् स्नातकोत्तरे पश्यामः। स्नातकोत्तरे अस्माकं किं लक्ष्यं भवेत्? संस्कृतभाव अभिव्यक्तेः क्षमतायाः दृढीकरणम्। अर्थात् ते यथा भावं स्वस्य प्रकटयिष्यन्ति सम्पूर्णरूपेण, यथा ते तेषां भावं प्रकटयिष्यन्ति तदर्थम् अस्माकं क्षमतायाः दृढीकरणम्। अर्थात् प्राथमिकस्तरे संस्कृतभाषया भावप्रकटनाय प्रकल्पः नास्ति, माध्यमिकस्तरे अस्ति, किन्तु तत्र दृढता कथम् आगमिष्यति तदर्थं स्नातकोत्तरे एव अस्माकं लक्ष्यं भवति एकं। पुनश्च अस्ति संस्कृतगद्यस्य विविधशैलीनां ज्ञानपरिपोषणं। संस्कृतस्य गद्ये ये भागाः सन्ति, नाटकविषये सामान्यं ज्ञानं भवतु, पुनश्च चम्पूविषये सामान्यं भवतु, एवं प्रकारेण विविधेषु स्तरेषु कथानां विषये ज्ञानं भवतु, अतः विविधशैलीनां ज्ञानप्रदानम् अत्र एकम् अन्यं लक्ष्यं भवति। परवर्ती लक्ष्यमस्ति कल्पना तर्क निरीक्षण समीक्षाशक्तीनाम् उच्चस्तरीयविकासः। अर्थात् पूर्वमेव अस्माकं लक्ष्यं किम् आसीत्? कल्पना भवतु, सर्जनात्मकशक्ति, एतेषां विषये तेषां यथा कथञ्चित् अपि विकासः भविष्यत् तदतु अस्माकं लक्ष्यम् आसीत् एव, किन्तु इदानीं लक्ष्यं किम् अस्ति? कल्पना भवतु, तर्कः भवतु, निरीक्षणं भवतु, समीक्षा, एतेषां विषये यथा तेषाम् उच्चस्तरीयविकासः भविष्यति तदपि अस्माकम् अत्र एकं लक्ष्यं भवति। संस्कृतसाहित्यस्य अपरसाहित्येन सह तुलनात्मक अध्ययनस्य क्षमतायाः विकासः। संस्कृतसाहित्यं स्वीकरोति, पुनश्च अन्येकं साहित्यं स्वीकरोति, संस्कृतसाहित्यं स्वीकरोति, पुनश्च संस्कृतगद्यसाहित्यम् अभिज्ञानशाकुन्तलं स्वीकरोति, कालिदासस्य, द्वितीय उत्कलस्य लावण्यवती उपेन्द्रभञ्जस्य एकं पुस्तकं स्वीकरोति। उभयोः मध्ये इदानीं सः तुलनां करोति, कस्य रचना कीदृशी अस्ति, कः कियत् अलङ्काराणां प्रयोगं करोति, एतत् सर्वमेव तत्र तुलनां करोति। अतः एतदपि अस्य अस्माकं कश्चन लक्ष्यं भवति एव। परवर्ती विषयः अस्ति नवीनसाहित्यिकप्रभृतिभिः सह परिचयप्रदानं, सर्जनात्मके शक्तेः च विकासः। केवलं संस्कृतसाहित्यम् इत्युक्ते केवलं वयं कालिदासः, भासः, हर्षः, भर्तृहरि एतेषां विषये एव चर्चां कुर्मः, कदापि नूतनसाहित्यिकानां विषये तेषां कृते परिचयं न भवति। अतः ये नूतनलेखकाः सन्ति तैः सह अपि सामान्यरूपेण यथा कथञ्चित् अपि परिचयं भविष्यति, पुनश्च तादृशाः ते कथञ्चित् अपि लेखकाः भविष्यन्ति, एतदपि अस्माकं कश्चन लक्ष्यं भवेत् एव। अर्थात् सामान्यरूपेण वदामः चेत् नूतनलेखकैः सह परिचयप्रदानं, पुनश्च सर्जनात्मकशक्तेः विकासः, एतदपि अस्माकं लक्ष्यं द्वयं भवति। अर्थात् ते स्वयं कथञ्चित् अपि संस्कृतभाषया स्वस्य भावं प्रकटयिष्यन्ति, स्वयमपि कथम् अपि लघुकथां लेखिष्यन्ति, तदर्थमपि अस्माकम् एकं लक्ष्यं भवेत् एव। इतोपि पाठ्य अतिरिक्तं संस्कृतसाहित्यपठनाय अभिप्रेरणं। यथा वयं सामान्यरूपेण पश्यामः
बहुत्र भवन्ति। तेषां विश्वविद्यालये महाविद्यालये प्रायतः विषयाः के भवन्ति, पाठ्यविषयाः अर्थात् मेघदूतं पूर्वमेघमेव भवति, अथवा अभिज्ञानशाकुन्तलस्य प्रथम अथवा द्वितीय भागं भवति, अङ्कं भवति। अतः तद्भागमेव छात्राः पठन्ति, अन्यान् अंशान् ते न पश्यन्ति। अतः अस्माकम् उच्चस्तरे लक्ष्यं, स्नातकोत्तरे लक्ष्यम् एवं भवेत्, पाठ्य अतिरिक्त्य अपि ते यथा किमपि संस्कृतसाहित्यं पठितुं प्रभवेयुः, तदपि अस्माकं कश्चन अत्यन्तं लक्ष्यं भवेत् एव। अतः सामान्यरूपेण वदामः चेत् उच्चस्तरे अस्माकं लक्ष्यं किं किम् अस्ति, भाव अभिव्यक्तेः क्षमता उत्पादनं, विविधसंस्कृतसाहित्यस्य परिचयप्रदानं, संस्कृतसाहित्येन सह अन्यसाहित्यैः सह तुलनां करणीयं, पुनश्च संस्कृतम् अतिरिच्य इतोपि किञ्चित् पठनम्, एतत् सर्वम् अस्माकं स्नातकोत्तरे लक्ष्यं भवति। इदानीं गद्यशिक्षणाय सोपानानां विषये सामान्यरूपेण चर्चां कुर्मः। केषुचित् स्थानेषु सोपानत्रयम् इति अपि प्रसिद्धं भवति, यतो प्रत्यक्षपद्धत्यां कुत्रचित् पञ्चविधाः भवन्ति, कुत्रचित् पद्धतित्रयं प्रचलन्ति, किन्तु समाजे इदानीं हर्वटीयपञ्चपद्धतिः चलति, तत्रापि पञ्चपद्धतीनामेव प्रयोगं भवति। केषुचित् स्थानेषु एव सोपानत्रयं प्रचलति। अतः सोपानत्रयाणां विषये सामान्यरूपेण वदामि, यतोहि त्रिषु सोपानेषु एव पञ्चसोपानानि निर्धारितानि सन्ति। प्रारम्भिकसमये उपस्थापना अथवा प्रस्तावना प्रथमं सोपानं, द्वितीय अस्ति उद्देश्यकथनम् अथवा उपस्थापना, तृतीय अस्ति प्रस्तुतीकरणम् अथवा प्रयोगः। उपक्रमः P3 इति वदन्ति, यथा प्रेजेण्टेशन्, प्रिपरेशन्, अन्ते अस्ति अप्लिकेशन् एवं वदन्ति। उपस्थापनमध्ये किं भवति, प्रस्तावनां करोति, पूर्वज्ञानेन सह संश्लिष्टं करोति। यदि फकीरमोहनविषये पाठयति, ते उत्कलस्य राजधानी किम् अस्ति, अथवा उत्कले के महान् महापुरुषाः आसन्, एवं प्रकारेण सामान्यपूर्वविषयेण सह सामान्यरूपेण परिचयप्रदानं करोति। उपस्थापना, अत्र विषयस्य उपस्थापनं करोति, उद्देश्यं वदति, अद्य वयं फकीरमोहन विषयं पठनस्य कः लक्ष्यम् अस्ति, किं लक्ष्यम् अस्ति, अथवा अद्य वयं सिंहस्य कथा पठनस्य किं लक्ष्यम् अस्ति, एतस्मिन् विषये एव सामान्यरूपेण तत्र कृष्णफलके स्वस्य पाठ्यबिन्दुं लिखति, पुनश्च उद्देश्यमपि वदति। तत्र परवर्ती समये प्रयोगे अस्ति आदर्शवाचनं करोति, तदनु अनुवाचनं करोति, पुनश्च काठिन्यनिवारणं करोति। काठिन्यनिवारणात् परमेव सः अन्य यत् किमपि अस्ति विषय अवबोधं करोति, सारांशं वदति, पुनश्च कांश्चन प्रश्नान् अपि पृच्छति, गृहकार्यं दत्वा कक्षां समापयति एव। एतदेव सामान्यरूपेण सोपानत्रयं यद् अस्ति तस्य एव प्रारूपं भवति एव। काठिन्यनिवारणाय अपि केचन विधयः पूर्वम् एव निर्धारिताः भवन्ति, तेषां विषये अपि सामान्यरूपेण वदामः। काठिन्यनिवारणाय अपि एकं श्लोकमपि वर्तते, पदच्छेदो पदार्थोक्ति विग्रहो वाक्ययोजना, पूर्व अपरो समाधानं व्याख्यानं पञ्चलक्षणम्। अर्थात् व्याख्यानस्य अपि पञ्चलक्षणानि सन्ति। किं किं, पदच्छेदः, काठिन्यनिवारणं कथं कुर्मः, पदच्छेदं कृत्वा अपि कुर्मः, यथा सम्भवति प्रश्नः अस्ति एव। अत्र वक्तुं शक्नुमः पदच्छेद संयुक्त भवति, संभवति, अत्र सम् इति उपसर्गः भवति, भवति, अत्र भूधातु लट् लकारः प्रथमपुरुष एकवचने भवति इति पदं सिद्धं भवति। तथैव भवन्तः अपि एकमेकं वाक्यं वदन्तु, एवं प्रकारेण वयं तेषां कृते वक्तुं शक्नुमः। अतः एतद् भवति पदच्छेदः। पदार्थोक्ति अर्थात् पदस्य अर्थम् अपि वक्तुं शक्नुमः, यथा स्वमातृभाषया अपि वक्तुं शक्नुमः पदार्थ अर्थमपि। विग्रहम् अर्थात् समस्तपदम् एकम् अस्ति, तस्य विग्रहं वाक्यं कृत्वा अपि वक्तुं शक्नुमः। अर्थात् लब्धचक्षु इति एकं पदम् आगच्छति पाठनकाले। लब्धचक्षु इत्यस्य व्यासवाक्यं कुर्मः, विग्रहवाक्यं। लब्धचक्षु अर्थात् नूतनः चक्षु। वाक्ययोजना, वाक्यनिर्माणद्वारा अपि काठिन्यनिवारणं कर्तुं शक्नुमः। एकं शब्दमस्ति आगच्छति एव इति, एव अव्ययपदम् अस्ति, अत्र वदामः एव अव्ययपदम् अस्ति। एकं वाक्यं वदामः सत्यमेव जयते, पुनश्च जलम् एव जीवनं। पूर्वापरसमाधानं, पूर्वापर अर्थात् पूर्वविषय, अपर अर्थात् आगामी समय। एवमपि किं नाम केचन उदाहरणानि, कथा इत्यादि उक्त्वा अपि तेषां कष्टस्य निवारणम् अपि कर्तुं शक्नुमः एव। व्याख्यानं कृत्वा अपि एकं बिन्दुः आगच्छति, तदपि व्याख्यानं कृत्वा अपि समाधानं कर्तुं शक्नुमः। अतः एते भवन्ति काठिन्यनिवारणस्य पञ्चलक्षणानि। अत्रापि केचन बिन्दवः निर्दिष्टाः सन्ति, यथा उद्बोधनविधि, विधीनां विषये अपि अत्र उल्लिखितः अस्ति। उद्बोधनविधिः अर्थात् अत्र अभिनयं कृत्वा वक्तुं शक्नुमः,
चित्रं प्रदर्श्य अपि वयं तस्य संशयस्य समाधानं कर्तुं शक्नुमः। प्रतिकृति अर्थात् मोडेल् कृत्वा अपि छात्राणां विषयस्य संशयस्य समाधानं कर्तुं शक्नुमः। क्रियाप्रदर्शनम् अर्थात् स्वयमपि तत्र कार्यं कृत्वा अपि छात्राणां समस्यायाः समाधानं कर्तुं शक्नुमः। प्रश्नः अपि आसीत् 2021 मध्ये एव उद्बोधनविधिः कुत्र चलति अर्थात् पठनक्षेत्रे एव उद्बोधनविधिः चलति। पठनकौशलस्य विकासाय उद्बोधनविधिः अथवा अभिनयद्वारा शिक्षकः तत्र पाठयति। परवर्ती अस्ति प्रवचनविधिः। प्रवचनरूपेण शिक्षकः अत्र वदति केवलं यथा प्रवचने प्रवचकः एव वदति अन्ये सर्वे शृण्वन्ति तथैव प्रवचनविधिः। अत्र अनुवादं कृत्वा संशयस्य समाधानं कर्तुं शक्नुमः। परिभाषा टीका अपि उक्त्वा अपि तत्र छात्राणां संशयनिवारणं कर्तुं शक्नुमः एव। अग्रे अस्ति व्युत्पत्तिः। अत्र साक्षात् प्रकृतिप्रत्ययः वक्तुं शक्नुमः, उपसर्गः वक्तुं शक्नुमः, सन्धिविषयज्ञानं, समास, तुलना, विलोमशब्द अपि उक्त्वा छात्राणां संशयस्य समाधानं कर्तुं शक्नुमः। अतः काठिन्यनिवारणाय एते विधयः एव व्यवस्थितरूपेण सन्ति एव। एते यदि वयं छात्राणां संशयनिवारणं कुर्मः चेत् छात्राणां बहु उपकारः भवति एव। गद्यपाठयोजनां यदा कदापि कुर्मः वयं तत्र एवं प्रकारेण किञ्चित् यदि वयं ध्यानं दद्मः, एतेषां यदि पालनं कुर्मः तर्हि छात्राणां ज्ञानवर्धनं भवति। यथा प्रारम्भिकसमये पूर्वज्ञानपरीक्षणं, परवर्तिसमये प्रस्तावना, उद्देश्यकथनं, तदनन्तरं प्रस्तुतीकरणम्, आदर्शवाचनम्, अनुवाचनं, अशुद्धिसंशोधनं, काठिन्यनिवारणं, परवर्तीकाले बौद्धप्रश्नाः, मौनवाचनं, विचारविश्लेषणात्मकप्रश्नाः भवन्ति, सारकथनं भवति, पुनरावृत्तिप्रश्नः, अन्ते गृहकार्यं भवति। यदि अनेन सोपानेन यदि वयम् एकवारं यदि कक्षां चालयामः छात्राणां बहु किमपि लाभः भवति एव। इदानीं केचन प्रश्नाः सन्ति, ये प्रश्नाः अत्यन्तं महत्त्वपूर्णाः सन्ति। पुनश्च संस्कृतगद्यसाहित्यसन्दर्भात् अपि प्रश्नाः आगामि समयेषु परीक्षासु भवितुमपि अर्हन्ति। इदानीम् एतेषां विषये सामान्यरूपेण चर्चां कुर्मः एव। डेस् वाक्यं गद्यं भवति। अत्र विकल्पाः सन्ति ब्रूतबन्धरहितं, ब्रूतबन्धयुक्तं, पुनश्च शब्दहीनं, किमपि न। सम्यक् उत्तराणि ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति ब्रूतबन्धरहितम् अर्थात् छन्दहीनं वाक्यम् एव गद्यम् उच्यते। यद् वाक्यं छन्दयुक्तं भवति तद् गद्यम् इति न उच्यते, किन्तु यद् वाक्यं छन्दयुक्तं भवति तदेव वाक्यं गद्यम् इति उच्यते। यत्र छन्दः नास्ति तदेव वाक्यं गद्यं। सम्यक् उत्तरं भवति ब्रूतबन्धरहितम् इति। परवर्ती प्रश्नं पश्यामः। सरलं व्यावहारिकं वाक्यं किम् उच्यते? अत्यन्तः सरलः प्रश्नः। यद् अस्माकं व्यवहारे भवति यत् वाक्यं सरलम् अस्ति तादृशं वाक्यं किम् उच्यते? पद्यं, गद्यं, व्याकरणं, प्रबन्धः। यदि सम्यक् रूपेण वदामः चेत् अत्र उत्तरद्वयं भवति। प्रबन्धः इति भवति, गद्यम् इति भवति, किन्तु व्यावहारिकदृष्ट्या सम्यक् उत्तरम् अत्र अस्ति गद्यम् इति। प्रबन्धे अपि तथैव सरलव्यावहारिकवाक्यानि भवन्ति एव। यदि विकल्पे गद्यं नास्ति चेत् प्रबन्धं चेतुं भवन्तः अर्हन्ति, अन्यथा गद्यमेव अत्र समीचीनं भवति। परवर्ती प्रश्नः अस्ति डेस् कवीनां निकषं वदन्ति? गद्यपद्यव्याकरणनाटकं। सम्यक् उत्तरं यदि पश्यामः अत्र सम्यक् उत्तरं भवति गद्यकवीनां निकषं वदन्ति। परवर्ती प्रश्नः अस्ति कुत्र प्रथमतया गद्यं द्रष्टुं शक्यते? रामायणे, यजुर्वेदे, गीतायां, किमपि न। गीता तु पद्यात्मका अस्ति एव, अतः पुनश्च रामायणम् अपि न। रामायणलौकिकसाहित्यस्य प्रथमं गद्यकाव्यम् इति वक्तुं शक्नुमः, किन्तु प्रथमं गद्यं दृश्यते यजुर्वेदे, अतः अत्र समीचीनम् उत्तरं भवति यजुर्वेदम् इति। यजुर्वेदे प्रारम्भिकसमये वयं गद्यं द्रष्टुं पारयामः। आदिवाङ्मयः कः पृच्छति चेत् तत्र भवति ऋग्वेदः, किन्तु गद्यवेदः कः इत्युक्ते यजुर्वेदः समीचीनम् उत्तरं भवति एव। परवर्ती प्रश्नं पृच्छामः। गद्यमुख्यतः कतिविधा? गद्यमुख्यतः द्विविधा भवति, दृश्यगद्यं, श्राव्यगद्यम् एवं प्रकारेण। परवर्ती प्रश्नः अस्ति वैदिकगद्यसाहित्यम् उदाहरणम्? उपनिषद, पुराणानि, अर्थशास्त्रं, कादम्बरी। सम्यक् उत्तरं भवति अत्र उपनिषत् वैदिकलौकिकस्य उदाहरणं भवति, अर्थशास्त्रं लौकिकस्य एव भवति, अतः सम्यक् उत्तरं भवति उपनिषद् इति। पौराणिकगद्यसाहित्यस्य उदाहरणं वारद्वयं प्रश्नः भवति एव। अस्तु, एतत् पौराणिकगद्यसाहित्यस्य उदाहरणम् उपनिषत्, पुराणानि, अर्थशास्त्रं, कादम्बरी। समीचीनम् उत्तरं भवति अत्र पुराणानि इति। शास्त्रीयसाहित्यस्य उदाहरणं उपनिषत्, पुराणानि, अर्थशास्त्रम्, आरण्यकं। सम्यक् उत्तरं भवति अर्थशास्त्रमेव। परवर्ती प्रश्नं पश्यामः।
गद्यसाहित्यस्य सामान्यम् उद्देश्यं किं? साहसोत्पादनं, कथोपकथनम्, उच्चपठनं, शब्दानुशीलनम् इति सामान्यरूपेण पश्यामः चेत् गद्यसाहित्यस्य मुख्यं लक्ष्यमस्ति शब्दानुशीलनम् एव। परवर्ती प्रश्नं प्रति गच्छामः। गद्यशिक्षणस्य मुख्य उद्देश्यं किं? भाषाज्ञान अभिबुद्धिकरणं, शब्दज्ञानं, भाषाज्ञानम्, उपरोक्तसर्वं। समीचीनम् उत्तरं भवति उपरोक्तसर्वमेव। कस्मिन् स्तरे छात्राणां शब्दकोशस्य बुद्धिकरणं शिक्षकस्य मुख्यं लक्ष्यं भवेत्? अत्र समीचीनम् उत्तरं भवति प्राथमिकस्तरे। प्राथमिकस्तरे एव छात्राणां शब्दकोशस्य वृद्धिः यथा कथञ्चित् भवेत् तदेव लक्ष्यं भवति। एते केचन अत्यन्तं महत्त्वपूर्णप्रश्नाः आसन्। येषां विषये अद्य वयम् अत्र चर्चां कृतवन्तः। पुनः मिलामः अन्यस्मिन् सत्रे। तावत्पर्यन्तं विरमामि मित्राणि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।